मन्त्रराजस्तोत्रम् अथवा बाणकृतं शिवस्तोत्रम्। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं। योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं। तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं। वरं वरेण्यं वरद मेढ्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तानां नरकार्णवतारणम्। आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं। ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं। जलरूपमग्निरूपमाकाशरूपमीश्वरं। वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थमवलीलया। भक्तजीवनमीशं च भक्तानुग्रहकारकम्। वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसोः परं। व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं। त्रिशूलपट्टिशधरं संमितं चन्द्रशेखरम्। इत्युक्त्वा राजेन नित्यं बाणः सुसंयतः। प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने। कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः। स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः। संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं। गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः। अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं। स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम्। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः। मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं। यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज। तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते। अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः। अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः। बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः। ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः। इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां
नानाप्रकारधर्मञ्च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यञ्च नित्यं स्तोत्रमनुत्तमम्। सौतिरुवाच इदञ्च कवचं प्रोक्तं स्तोत्रञ्च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारञ्च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तानां नरकारणवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वा राजेन नित्यं बाणः सुसंयतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनाद्ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः
ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं। यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं। योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं। तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं। वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तानां नरकार्णवतारणम्। आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं। ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं। जलरूपमग्निरूपमाकाशरूपमीश्वरं। वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थमवलीलया। भक्तजीवनमीशं च भक्तानुग्रहकारकं। वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसोः परं। व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं। त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम्। इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः। प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने। कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः। स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः। संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं। गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः। अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं। स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम्। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः। मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं। यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज। तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते। अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः। अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः।
बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मां भक्त्या शृणोति यः ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरद मेढ्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तानां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं। वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम्। इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं। गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम्। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम्। यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः
अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च माशं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तानां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्ता यं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद् बन्धुविच्छेदो न भवेत् तस्य भारते
अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम् सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरद मेढ्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तानां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्ता यं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम् भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज
तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते, अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः, अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः, बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः, ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां, नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं, यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं, योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं, तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं, वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तानां नरकार्णवतारणम्, आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं, ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं, जलरूपमग्निरूपमाकाशरूपमीश्वरं। वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्, आत्मनः स्वपदं दातुं समर्थमवलीलया। भक्तजीवनमीशं च भक्तानुग्रहकारकं, वेदानशक्ता यं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसोः परं, व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं। त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम्, इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः। प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः, इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने। कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्, इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः। स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्, अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः। संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं, गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः। अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं, कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं। स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम्, भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः। मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं, यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत्
निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तानां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं। वेदानशक्ता यं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम्। इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं। गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम्। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः
मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं। यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तानां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं। वेदानशक्ता यं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम्। इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं। गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं
स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम्। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः। मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम्। यक्ष्मग्रस्तो वर्षमेक मास्थिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः। अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः। बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः। ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां। नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं। यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं। योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं। तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं। वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तानां नरकार्णवतारणम्। आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं। ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं। जलरूपमग्निरूपमाकाशरूपमीश्वरं। वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थमवलीलया। भक्तजीवनमीशं च भक्तानुग्रहकारकम्। वेदानशक्ता यं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसोः परं। व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं। त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम्। इत्युक्त्वा स्तवराजेन नित्यं बाणः सुसंयतः। प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने। कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः। स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः। संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं। गलत्कुष्ठी महाशूली वर्षमेकं शृणोति यः।
अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवम्। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनम्। यक्ष्मग्रस्तो वर्षमेक मास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः। इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगीश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरद मीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तानां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं। वेदानशक्ता यं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम्। इत्युक्त्वास्तवराजेन नित्यं बाणः सुसंयतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः
संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत्तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत्तस्य शङ्करस्य प्रसादतः इहलोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमं यः शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमं। श्रीब्रह्मवैवर्ते महापुराणे ब्रह्मखण्डे शौतिशौनकसंवादे स्तवराजोऽयमूनविंशोऽध्यायः। कार्तिक मास में नित्य इस स्तोत्र को श्रवण करने से भगवान शंकर जी की कृपा से समस्त प्रकार के संकट दूर होते हैं। प्रभावशाली स्तोत्र पाठ आप अवश्य श्रवण करें। यदि हमारे चैनल में नए हैं तो चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।